चक्रेण विजलानः कदया तरयामास अद्रितमसुरेश्वर स्वाहायं क्षेत्रपाले भगवष्टविचक्रभिन्नस्य रुधिरसर्पसम्भवै सहस्रसुरगणव्याप्तः तत्प्रमाणि महाश्री स्वाहायं क्षेत्रपाले भवसत्याजधानकोमारी पराहि च तथासिनः महेश्वरी त्रिशूलेन रक्तबीजमासुर स्वाहायं क्षेत्रपाले ॐ सुचापि गदया दत्यां शरवैव हरपृथां मातृकोपसमाविष्टो रक्तबीजमासुर स्वाहायं क्षेत्रपाले तस्याहतसबहुदां सत्ये सुराजविभुभिः उपातो च विरक्तोघ तेन संस्थितसोऽसुर स्वाहायं क्षेत्रपाले तस्यासुरं सम्पत्तिः रसुरे सकलं जगत् तप्तमासि ततो निदा भजमाजसुरतमो स्वाहायं क्षेत्रपाले सुरां दृष्ट्वा चण्डिका प्रासुरा उवाच कलिचमुण्डे पुष्टीनां वदनं स्वाहायं क्षेत्रपाले पापसम्भूता रक्तबिन्दुना महासुरः रक्तबिन्दुना चत्व भक्ततेन देविना स्वाहायं।